करो। येनाक्षरसमं नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैर्गुणं महर्षिभिर्हर्दिवं तौष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। अस्माकं प्रकरणे कृत्यप्रकरणे इदानीं पायसान्नाय्य इति सूत्रं तु समाप्तमस्ति। पान्नसान्नाय्य निकाय ध्याय्य धाय्या मानहविर्निवास सामिधेनीषु इति सूत्रमिदानीं ह्यः अस्माभिः पूर्णं विवृतम्। इदानीं पुनः अग्रे गच्छामः। अग्रिमं सूत्रमस्ति, अहमुक्तवान् इतः परम् अन्तिमसूत्रपर्यन्तं केवलं निपातनम् एव भवति, रूपाणां निपातनं भवति। तत्र विधिसूत्राणि इति तु न, केवलं निपातनं भवति। एवम् एतस्य एवं प्रयोगः कर्तव्यः, एतस्य एवं प्रयोगः कर्तव्यः। तर्हि तत्र किं वैशिष्ट्यम् इति वयं तत्र मध्ये विवरणं कुर्मः। प्रक्रिया इति केवलं दर्शयितुं, तत्र किं निपातयति इति दर्शनाय तद्वयं वदामः तावदेव। परन्तु वस्तुतः निपातित रूपाणां प्रक्रिया इति तु नास्ति एव। तत् आचार्येण एतस्य प्रयोगः एवं करणीयः इति उक्तमस्ति, तदेव अस्ति। तर्हि इदानीम् अग्रिमं सूत्रमस्ति, तत्र क्रतौ एकनिमेषः, क्रतौ कुण्डपाय सञ्चायौ इति अग्रिमं सूत्रम्। क्रतौ कुण्डपाय सञ्चायौ इति अस्ति। कुण्डपाय सञ्चायौ इति तत्र पश्यामः। सूत्रमस्ति भवतां पुरतः इदानीं। क्रतौ कुण्डपाय सञ्चायौ इति अस्ति। क्रतौ इति एकं पदं, कुण्डपाय सञ्चायौ इति अपरं पदम् इति पदद्वयं तत्र अस्ति। कुण्डपायश्च सञ्चायश्च तयोः इतरेतरयोगद्वन्द्वः तत्र समासः। कुण्डपायश्च सञ्चायश्च इति कुण्डपाय सञ्चायौ इति प्रथमा द्विवचनं। क्रतौ इति क्रतुशब्दस्य सप्तम्यन्तम् एकवचनं क्रतौ इति अस्ति। ण्यत् इति तत्र भवति, कृत् इति भवति। पूर्वोक्तप्रकारेण तृतीयाध्यायस्य प्रथमपादस्य एव विषयः चलति इति कृत्वा पूर्वोक्त अधिकाराः यथा पूर्वम् अत्रापि भवति। प्रत्ययः, परश्च, आद्युदात्तश्च, कृत्याः, धातोः इत्यादि ये प्रत्ययाः भवन्ति, ये विषयाः भवन्ति, अनुवृत्ति अधिकारविषयाः यथा पूर्वं चलति। तर्हि तत्र द्वौ शब्दौ अत्र निपाद्यते। कौ द्वौ शब्दौ? कुण्डपाय इति शब्दः, सञ्चाय्य इति शब्दः, शब्दद्वयम् अत्र निपात्यते। कस्मिन् अर्थे? क्रतौ अभिधेये, क्रतु अर्थे, यागविषये, यागसम्बन्धी विषये, यत्र यागविषयः भवति। क्रतु इति यागः, यज्ञः। तत्र यज्ञसम्बन्धी, यत्र यस्मिन् यज्ञे यदा सोमरसः भवति, यज्ञेषु सोमयागादिकं भवति, तत्र सोमरसादिकं भवति। तर्हि सोमरसादिकं भवति चेत् तद् तस्य पानविधिरपि अस्ति। तत्र कुण्डेन तद् पिबति, कुण्डेन पीयते इति। अर्थात् सोमरसः, कुण्ड इति एवं बृहदाकारघटः नास्ति। कुण्ड इति कश्चन चमसविशेषः स्यात्। कुण्डेन सोमरसं पिबति चेत् पुनः ऋत्विक् तु यागमेव कर्तुं न शक्नोति अग्रे। तेन कारणेन तत्तु एवमस्ति। तत्र कश्चन एतत् सर्वम् औपचारिकमस्ति। तत्र
कुत्रचित् यागेषु सोमरसः भवति, यदा कुत्रचित् यागेषु सुरा अपि भवति, सोम इव भवति, अनन्तरं फर्मेण्टेड् जो भवति यद् भवति तद् सुरा भवति, मद्यमपि भवति। यदा सौत्रामणि इति यागः अस्ति, सौत्रामणि इति यागे तत्र सुरापानं भवति, मद्यपानं भवति। तर्हि एकैकस्य यागस्य एकैकं वैशिष्ट्यम्। यदि मद्यपानं भवति इति अर्थः एककुण्डपरिमितं मद्यं स्वीकृत्य पीत्वा पुनः तत्र शयनं करोति इति नास्ति। तत्सर्वम् एकम् औपचारिकं किञ्चित् एवं धार्मिकं कार्यं तथा तद्वदस्ति। कुण्डपाय, कुण्डेन पीयते अस्मिन् सोमः कुण्डपायः क्रतुः इति तस्य विग्रहवाक्यं। तत्र कुण्डेन पीयते, सिद्धान्तकौमुद्यां पश्यतु, तत्र एतस्य विग्रहवाक्यं दत्तमस्ति, पश्यतु। कुण्डेन पीयते अस्मिन् इति कुण्डपायः क्रतुः, क्रतुविशेषः इत्यर्थः, क्रतुविशेषः इत्यर्थः। तर्हि एवमस्ति, कुण्डपायः इति प्रयोगः, कुण्डपायः इति ज्ञातम् अस्माभिः। तर्हि कथं तस्य रूपं भवति इति पश्यामः। अस्मिन् सूत्रे शब्दद्वयं निपात्यते, कुण्डपाय्य अनन्तरं सञ्चाय इति। तर्हि कुण्डेन पीयते इति अस्ति, कुण्डेन पीयते, कुण्डेन पाधातु वयम् इतः पूर्वं दृष्टवन्तः इति अहं भावयामि। तेन कारणेन धातुविषयकं किमपि करणीयं वा? पाधातु इतः पूर्वमपि वयं दृष्टवन्तः। पापाने इति अस्ति, तत्र पुनः तत्र पिबति इति रूपं भवति, भवन्तः जानन्ति। तेन कारणेन तस्मिन् विषये अधिकविवरणस्य आवश्यकता नास्ति। कुण्डपायः इति शब्दः अस्ति, कुण्डपायः, कुण्डेन पीयते इति। तर्हि कुण्ड इति शब्दः भवति, ता इति तस्य तृतीया एकवचनस्य कुण्डेन पीयते इति अस्ति खलु। तर्हि कुण्ड ता, तदनन्तरं किं भवति? अग्रिममस्ति पाधातु, तस्मात् पुनः अनेन तत्र निपात्यते, तत्र ण्यत् प्रत्ययः निपात्यते। एवं भवति प्रक्रियायाः आरम्भः। कुण्ड टा इत्युक्ते कुण्डेन इति, कुण्डेन इत्यस्य कुण्ड अनन्तरं टा प्रत्ययः। यदा पुनः तत्र टुण्डटा इति भवति, तर्हि तत्र उपपदमतिङ् इति एकं सूत्रमस्ति समासप्रकरणे। उपपदमतिङ् इति सूत्रेण तत्र किं भवति इत्युक्ते एतयोः समासः भवति। कुण्डेन प्लस् पीयते इति अनेन एतन्मध्ये समासः भवति। समासोत्तरं किं भवति इत्युक्ते तत्र सुप्पु प्रत्ययः तत्र किं भवति? लुप्यते। तर्हि ट इत्येव अवशिष्यते, ट लुप्यते। कुत्र किञ्चित् म्यूट् कुर्वन्ति चेत् वरं सर्वैः, कुत्रचित् बहु ध्वनिः आयाति। एकवारं पश्यन्तु, भवतां डिवैस् पश्यतु एकवारं, कृपया म्यूट् कुर्वन्तु। यदा किमपि वक्तव्यमस्ति तदा भवन्तः अन्म्यूट् कृत्वा वदन्ति। यदि भवन्तः लैपटॉप यूस् कुर्वन्ति अथवा कंप्यूटर यूस् कुर्वन्ति, तत्र कीबोर्ड मध्ये एतदस्ति खलु, स्पेस बार अस्ति। यदि स्पेस बार यदा प्रेस् कृत्वा वदन्ति तर्हि भवन्तः तत् अन्म्यूट् भवन्ति, अनन्तरं तद् आटोमेटिक् म्यूट् भवति। तर्हि कुण्ड इति अनन्तरं प इति भवति। कुण्ड प अनन्तरं य इति अभवत्। इदानीं समासः जातः। तेन कारणेन तत्र सुबोधातु प्रातिपदिकयोः इति कश्चन नियमः अस्ति। तद् आधारेण तत्र टा इति सुप्पु प्रत्ययस्य लुक् लोपः भवति। तर्हि कुण्ड प य। वयं जानीमः, वयं ह्यः एकं सूत्रं दृष्टवन्तः, आतो युक् चिन्कृतोः इति सूत्रम्। आतो युक् चिन्कृतोः इति सूत्रेण तत्र किं भवति? तत्र युक् आगमः भवति। युक् आगमः भवति चेत् किं भवति? युक् इति भवति, पश्यतु, अनन्तरं य इति प्रत्ययः भवति। कुण्ड पाधातु युक् आगमः, तदनन्तरं पुनः किम् अभवत्? इदानीं ण्यत् प्रत्ययः। तदनन्तरं किम् अग्रे गच्छति? तर्हि इदानीम् अभवत्। इदानीं पश्यतु, कुण्ड पा अनन्तरं युक् आगमस्य य,
तदनन्तरं पुनः किं भवति युकागमस्य य तदनन्तरं ण्यत् प्रत्ययस्य य कुण्डपाय इति रूपं भवति कुण्डपाय इति प्रातिपदिकं तस्मात् सुप्रत्ययः भवति कुण्डपाय सु कुण्डपायः इति पुल्लिङ्गशब्दः कुण्डपाय सु इति भवति सुप्रत्ययस्य करवसानयोर्विसर्जनीयः ससजुषोरुः करवसानयोर्विसर्जनीयः इति विसर्गे कुण्डपायः इति रूपं भवति कुण्डपायः इति भवति। अग्रिममस्ति तत्र अपरः शब्दः निष्पादितः अस्ति निपातितः अस्ति सञ्चाय्यः इति शब्दः सञ्चाय्यः इति शब्दः अत्र अस्ति क्रतुसन्दर्भे एव शब्दः सञ्चाय्यः सञ्चीयते असौ इति सञ्चाय्यः पश्यतु अत्र अस्ति सञ्चीयते असौ इति सम उपसर्गपूर्वक किं भवति चिनु धातु भवति सञ्चीयते चिन्यचयने समपूर्वक चिन्यधातोः णित् प्रत्ययः भवति तत्र इदानीं स्पष्टमस्ति वयं प्रक्रियां पश्यामः तर्हि कुण्डपाय सञ्चाय इत्येतौ शब्दौ निपात्यते क्रतौ अभिधेये कुण्डशब्दे तदभवत् कुण्डशब्दे एतत् रूपं जातं तत्र एतत् जातं कुण्डशब्दे तृतीयान्ते उपपदे पिबतेः धातोः अधिकरणे यत् प्रत्ययः निपात्यते इति उक्तं ण्यत् प्रत्ययः अस्ति वस्तुतः तत्र अस्तु नाम कुत्रचित् अत्र दोषाः सन्ति एनिवे भवतु। इदानीं पश्यामः सम कथमस्ति रूपं सम इति अस्ति सञ्चीयते सम इति उपसर्गः सम उपसर्गपूर्वक किं भवति ची धातु सम उपसर्गपूर्वक ची धातु चिन्यचयने इति धातुं वयं दृष्टवन्तः इतः पूर्वं एकवारं पश्यामः चिन्यचयने इति अस्ति धातु यदा चिनोति चिनुते इति रूपद्वयमस्ति इति वयं दृष्टवन्तः इतः पूर्वमपि आगतः धातुः अस्ति अस्माकं चर्चायां तेन एतस्मिन् विवदे इदानीं विवरणस्य आवश्यकता नास्ति। तर्हि सम चिन तदनन्तरं तत्र य तर्हि सञ्चाय्य इति भवति अनन्तरम् इकारस्य तत्र आकारादेशः भवति आय इति आदेशः भवति एतत् सर्वं निपातितमस्ति एवं तत्र किमपि नास्ति तत्र च अनन्तरं तत्र इकारस्य स्थाने आय इति आदेशः तदनन्तरं पुनः अस्माकं य प्रत्ययः इदानीम् अभवत् रूपं सञ्चाय्य इति तस्य मोनुस्वारः इति सूत्रेण अनुस्वारः भवति अनुस्वारस्य इ परसवर्णः इति परसवर्णः भवति तर्हि सञ्चाय्य इति तत्र प्रातिपदिकं भवति सम् प्रथमं तु अनुस्वारः भवति चेत् सञ्च आय य इति भवति सञ्च आय तदनन्तरम् अनुस्वारस्य परसवर्णः इति तत्र एवं भवति। तत्र सञ्चाय्य इति रूपं भवति तत्र तावदेव तत्र सञ्चाय्य इति ञकारः भवति। अस्तु नाम तत्र तावत् पर्याप्तं तत्र विवरणं। कुण्डेन पीयते अस्मिन् सोमः इति कुण्डपायः क्रतुः सञ्चीयते अस्मै इति तत्र सञ्चाय्यः इति भवति। तस्यापि आगमनमस्ति अग्रे गच्छामः। अग्रिममस्ति कुण्डपायः एतदभवत् अग्रिमं सूत्रमस्ति अग्नौ परिचाय्य उपचाय्य समूह्याः इति अस्ति। अग्नौ परिचाय्य उपचाय्य समूह्याः इति अग्रिमं सूत्रम् एवमेव निपात्यते निपातनमेव अस्ति अत्रापि निपात्यते सूत्रं पश्यामः वयं कौमुद्यां अग्नौ
परिचाय्य उपचाय्य समूह्याः इति द्विपदं सूत्रम्। अग्नौ इति सप्तमी एकवचनं, तदनन्तरं तत्र समासः अस्ति, तत्र परिचाय्यश्च उपचाय्यश्च समूह्यश्च इति तेषाम् इतरेतर योग परिचाय्य उपचाय्य परिचाय्यश्च उपचाय्यश्च समूह्यश्च तेषाम् इतरेतर योगद्वन्द्वः परिचाय्य उपचाय्य समूह्याः इति तस्य विग्रहमस्ति। तत्र प्रथमा बहुवचनमस्ति। परिचाय्य उपचाय्य समूह्याः इति प्रथमा बहुवचनम्। अत्रापि विषयः एवमेवम् अस्ति। तत्र किं भवति, अग्निधारणं यज्ञसम्बन्धी विषयः। अग्निधारणार्थं यः स्थलविशेषः भवति, यज्ञनिमित्तं कश्चन स्थानविशेषः भवति, स्थलविशेषः भवति। किमर्थम्? अग्नि आधाननिमित्तम् अग्निधारणम् इति उच्यते। तर्हि अग्निधारणनिमित्तं यः स्थलविशेषः भवति, तस्य स्थलविशेषः अभिधेयः भवति। तस्मिन् अर्थे परिचाय्य उपचाय्य समूह्य इति त्रयाणां शब्दानां निपातनं क्रियते। अत्र त्रयाणां शब्दानां निपातनम् अस्ति। इत्युक्ते ण्यत्तादि प्रत्ययाः भवन्ति इत्यर्थः। पश्यतु काशिका, परिचाय्य उपचाय्य समूह्य इत्येते शब्दाः निपात्यन्ते अग्नौ अभिधेये इति अस्ति। तर्हि परि उपसर्गपूर्वक ची धातोः परिचाय्य इति भवति। अनन्तरं तत्र एकस्य एवमेवं द्रष्टव्यम् अस्ति। उपसर्गपूर्वक चयच्छि धातोः उपचाय्य इति रूपं भवति। वह प्रापणे इति धातुः अस्ति। वह प्रापणे सम उपसर्गपूर्वक वह धातोः समूह्य इति शब्दस्य व्युत्पत्तिः भवति। एवं त्रयः शब्दाः अत्र अग्नि इति अभिधेयः भवति। यत्र क्रतुसम्बन्धी अग्निविशेषः, अग्निधारणार्थं स्थलविशेषः इत्यर्थे उपचाय्यः समूह्यः अनन्तरं परिचाय्यः इति एते शब्दाः निपात्यन्ते इत्यर्थः। तत्र यदा तत्र एवमस्ति। अन्यत्र तु यदा अन्यत्र इत्युक्ते यदा एषः अर्थः यत्र न भवति, तत्र परिचेयम् उपचेयं संवाह्यम् इति रूपत्रयं भवति। तदन्य यत् प्रत्ययः भूत्वा तत्र एवं भवति। परिचयम् इत्यादि रूपाणि भवन्ति। मनोरमा सिद्धान्तकौमुदी अग्निधारणार्थे स्थलविशेषे एते साधवः इति। एते कुत्र साधवः? अग्निधारणार्थे स्थलविशेषे इति कौमुदी। अग्निधारणम् इति विषयः यत्र भवति, तत्र अग्निधारणस्य कृते स्थानं तदेव पूर्वोक्तं प्रकारमेव तत्र इदानीम् अत्रैव प्रतिपादितम्। अग्निशब्दः इष्टकार चित्तस्तण्डिल विशेषे वर्तते इति। अर्थात् तत्र यागस्य कृते इष्टिकाः इत्यादिकं स्थापयति, तत्र मृदा च अग्निः चीयते। अथ तत्र एतत् तद् यागसम्बन्धी विषयः, तदस्माकम् इदानीम् अत्र चर्चायाः विषयः नास्ति। तत्र धातु ची धातु अस्ति इति कृत्वा पुनः तत्र विशेषतया किमपि वक्तव्यं नास्ति। तत्र वयं रूपाणि पश्यामः एकवारं। परिचाय्य इति रूपमस्ति। परिचाय्य इति रूपस्य एकवारं विवरणं पश्यामः। समानमस्ति अन्यदपि। उपचाय्य परिचाय्य समानमस्ति। परि इति उपसर्गः, अनन्तरं ची धातु। परि इति उपसर्गः ची धातु, परि उपसर्गपूर्वक ची धातु, ण्यत् प्रत्ययः भवति। परिचिय इति भवति। तत्र परिचिय इति अस्ति। परिचिय इति स्थिते तत्र किं भवति? पूर्वोक्तप्रकारेण सर्वं यथा पूर्वं चलति। तत्र ची इत्यस्य इकारस्य स्थाने आय इति भवति। च इत्यस्य आय इति भवति। तर्हि परि अभवत्, अनन्तरं च अभवत्,
च तदनन्तरं तस्य स्थाने आय इति भवति, आय इति भवति, आय इति छि इति इकारस्य स्थाने आय भवति। तदनन्तरम् अस्माकं सः प्रत्ययः भवति। कः प्रत्ययः? य इति प्रत्ययः एवं भवति। तर्हि मिलित्वा परिचाय्य इति प्रातिपदिकं भवति। मिलित्वा किं भवति? परिचाय्य इति प्रातिपदिकं। परिचाय्य इति प्रातिपदिकं। परि इत्यस्य स्थाने उप इति स्थापयति चेत् उपचाय्य इति भवति। सुप्रत्ययः भवति। सुप्रत्ययः रुत्ते विसर्गे परिचाय्यः इति रूपं भवति। एवमेवं समानं परि इत्यस्य स्थाने उप इति। एतस्य सर्वस्य अर्थः अस्ति अग्निस्थापनार्थं स्थानविशेषः इत्यर्थः। उप उपसर्गपूर्वक ची धातु, तर्हि उपचाय्यः इति रूपं भवति। तदनन्तरं पुनः अग्रिममस्ति, तत्र किमस्ति? समूह्यः इति शब्दः अस्ति। समूह्यः, समूह्यः इति शब्दः। वह प्रापणे इति धातुः अस्ति। वह प्रापणे, वह प्रापणे इति धातुः अत्र अस्ति। उभयपदी अस्ति। वहति इत्यपि रूपमस्ति, वहते इत्यपि रूपमस्ति। तत्र रूपद्वयमस्ति। तत्र वहति, वहतः, वहन्ति इति, वहते, वहेते, वहन्ते इति तत्र रूपद्वयं भवति। तत्र वह धातु, वह धातु भुवादि प्रकरणे अस्ति। उभयपदी कर्मकधातु अनिट्। तर्हि एतस्य आधारेण सम इति उपसर्गः, सम इति उपसर्गः, तदनन्तरं पुनः किं भवति? सम उपसर्गपूर्वक वह धातु, वह धातु, सम उपसर्गपूर्वक वह धातु भवति। तत्र किं भवति? तत्र एतेन सूत्रेण तत्र पुनः ण्यत् प्रत्ययः य भवति, य भवति। तदनन्तरं पुनः किं भवति? वकारस्य स्थाने तत्र सम्प्रसारणं भवति। भवन्तः जानन्ति एतत् बहुवारम् आगतम् एतादृशविषयः। सम्प्रसारणं भवति चेत् सम अनन्तरं वकारस्य सम्प्रसारणे किं भवति? उकारः भवति। तदनन्तरम् उकारोत्तरम् अकारः भवति। तदनन्तरं तत्र एकः कः विषय धातु वः इति अस्ति। एवं भवति, रैट्? एवं भवति सम्प्रसारणं। वकारस्य सम्प्रसारणे उ, वकारोत्तर अकारः, तदनन्तरं हकारः, तदनन्तरं य इति अभवत्। तदनन्तरं किं भवति? सम, तदनन्तरं किं भवति? सम्प्रसारणाच्च इति सूत्रेण, सम्प्रसारणाच्च इति सूत्रेण किं भवति? पूर्वरूप एकादेशः भवति। पूर्वरूप एकादेशः इत्युक्ते एवं भवति। सम उ ह अनन्तरं य इति भवति। सम उ ह इति भवति। इदानीं पश्यतु, अत्र उकारस्य एकः दीर्घोऽपि निपात्यते। अत्र दीर्घः अपि निपात्यते। अत्र दीर्घः नास्ति वस्तुतः, परन्तु सः दीर्घः अपि निपातितः अस्ति, सूत्रेण नास्ति। सम, तदनन्तरं किं भवति? तत्र ऊह इति भवति। ऊह इति तत्र दीर्घः अपि निपातितः। तदनन्तरं यकारः। पश्यतु, इदानीं सम ऊह य इति भवति। सम ऊह मिलित्वा समूह्य इति प्रातिपदिकं भवति। समूह्य इति प्रातिपदिकं भवति। तत्रापि एवमेव अस्ति। समूह्यः इति, समूह्यः इति तत्र सुप्रत्यये रुत्वे विसर्गे समूह्यः इति रूपं। सुप्रत्ययः, सुप्रत्यये पुनः रुत्वं, रुत्वस्य पुनः विसर्गः, तर्हि एवं समूह्यः इति तत्र रूपनिष्पत्तिः भवति। समूह्यः इति तस्मिन् सूत्रे इदानीं पश्यामः। इतोपि किमपि न, तावदेव वक्तव्यमस्ति। तत्र संवाह्यम् इति अपरं रूपम् अत्र दत्तमस्ति। कुत्रचित् मम हस्ते यत् पुस्तकमस्ति तत्र तु अच्छा संवाह्यम् इति रूपमस्ति, क्षम्यताम्। कुत्रचित् समूह्यम् इत्यपि मया दृष्टम्। अत्र सूत्रे तु समूह्य शब्दः अस्ति, परन्तु उदाहरणे तु संवाह्यम् इति दृश्यते। अत्र किमिति पश्यामः। संवाह्यं न, समूह्यमस्ति, कारण सूत्रं यदस्ति तत् प्रमाणं। समूह्याः इति सूत्रमस्ति।
कुत्रचित् संवाह्यमित्यपि दृश्यते एनिवे समूह्यमित्येव न वयं पश्यामः आचार्य अत्र अन्यत्र अन्यत्र परिचयम् उपचयं संवाह्यमिति स्यात् रैट् रैट् हा अन्यत्र अस्ति अन्यत्र अस्ति रैट् रैट् ओके सत्यं सत्यम् अन्यत्र तु परिचयम् इति अत्र तु समूहे इत्येव रैट् अहं चिन्तितवान् मम किञ्चित् भ्रमः जातः वा इति न अस्तु अग्रे गच्छामः एतत् समाप्तम् अत्र अन्यत्र तु परिचयम् अचो यत् भवति परिचयम् उपचयं संवाह्यम् इति रूपत्रयं भवति तत्र अग्रिमं सूत्रं तत्र किमस्ति अग्रिमं सूत्रं चित्त्यग्निचित्ते च इति अग्रिमं सूत्रं चित्त्यग्निचित्ते च चित्त्याग्निचित्ते इति तत्र अग्रिमं सूत्रं तत्र किमस्ति चित्यश्च अग्निचित्त्या च चित्यश्च अग्निचित्त्या च इति तत्र प्रथमा द्विवचनं चित्यश्च अग्निचित्त्या च इतरेतरयोगद्वन्द्वः चित्त्यग्निचित्ते इति अस्ति चित्त्यग्निचित्ते इति तत्र भवति चित्त्यग्निचित्ते इति भवति द्वितीया बहुवचनं च इति अव्ययम् च इति अव्ययम् तदनन्तरं पुनः किं भवति च इति अव्ययं कृत् इति अस्ति तृतीयाध्यायस्य एव तत्र प्रकरणम् अनुवर्तते चीयते अस्मै इति चित्यः अग्निः इति अस्ति अग्निविशेषः क्रतुविशेषः चित्यशब्दः अग्निशब्दः अग्निचित्त्या शब्दश्च निपात्यते एवमस्ति एतयोः द्वयोः निपातनं करोति सिद्धान्तकौमुदी पश्यतु चीयते असौ इति चित्यः अग्निः अग्नेः चयनम् अग्निचित्त्या इति तत्र प्रयोगः भवति चीयते इति चयनं करोति इत्यर्थे चीयते अस्मै इति तत्र तस्मिन् अर्थे तत्र चित्यः अग्निः चित्यः नाम अग्निः यज्ञसम्बन्धी अग्निः चित्यः इति अग्निः भवति वयं तत्र शब्दद्वयं चिञ्चयने इति धातोः अग्निचित्त्या इति शब्दः अपि निपातितः अस्ति चित्यः इति शब्दः अपि निपातितः अस्ति तत्र एवमस्ति चिञ्य एतदेव तत्र चिञ्य धातु चिञ्चयने इति धातु भवति चिञ्चयने पश्यामः चिनोति इत्यस्य तत्र भावार्थे किं भवति चीयते इति उक्तं तत्र चिनुते इति चीयते इति तस्य भावार्थे तत्र चीयते असौ इति चित्यः चीयते असौ इति चित्यः तत्र ची धातु चिञ्चयने इति ची धातु ची धातोः चित्यः इति शब्दः निपात्यते तत्र ची धातु नेत् प्रत्ययः निपातितः भवति कथं रूपं भवति इति पश्यामः ची इति धातु तदनन्तरं या रैट् तदनन्तरं तत्र ह्रस्वस्य तत्र पिति कृति तुक् इति तुकागमः भवति तुकागमः भवति चेत् ची ह्रस्वस्य पिति कृति तुक् इति तुकागमः अनन्तरं य एतत् सूत्रं वयं पठितवन्तः ह्रस्वस्य पिति कृति तुक् इति सूत्रं वयं पठितवन्तः तेन ची अनन्तरं त अनन्तरं य इति चित्य इति रूपं भवति चित्य इति प्रातिपदिकं तस्मात् सुप्रत्ययः प्रथम एकवचने सुप्रत्ययः किं रूपमस्ति चीयते असौ इति चित्यः इति पुल्लिङ्गरूपमस्ति चित्यः इति सुप्रत्यये रुत्वे विसर्गे चित्यः इति रूपस्य निष्पत्तिः भवति चित्यः इति भवति रैट् अग्नेः चयनम् अग्निचित्त्या इति अग्रिमम् अस्ति अग्नेः चयनम् इति तत्र किं भवति अग्नेः चयनम् इति तत्र उपपदसमासः भवति
उपपदसमासः भवति। तत्र किं भवति अग्नि इति शब्दः भवति। तस्मात् कः प्रत्ययः ङस् प्रत्ययः षष्ठी अस्ति खलु ङस् प्रत्ययः ङस् प्रत्ययः भवति ङस् प्रत्ययः तदनन्तरं किं भवति ङस् प्रत्ययानन्तरं ची धातु अनन्तरं य नेत् प्रत्ययः एवं भवति। तत्र ङस् प्रत्ययः अग्नेः इति षष्ठी अग्नेः इति षष्ठी इति कृत्वा तत्र ङस् प्रत्ययः अग्निङस् इति भवति। अग्निङस् इति पुनः नेत् प्रत्ययः तत्र उपपदसमासः भवति चेत् तदनन्तरं तस्य ङस् प्रत्ययस्य लोपः भवति। तर्हि तत्र ची अनन्तरं य एवं भवति अग्नि ची य इति भवति। पूर्वं यथा उक्तं तथैव यथा पूर्वम् अत्रापि तुक्कागमः भवति। तुक्कागमस्य त इति अवशिष्यते य क्षम्यताम् अग्नि ची तुक्कागमः य इति मिलित्वा प्रातिपदिकम् अग्निचित्य इति प्रातिपदिकं भवति। अग्निचित्य इति प्रातिपदिकम्। अग्निचित्य राइट एवं भवति। अग्निचित्य इति प्रातिपदिकं भवति। अग्निचित्य इति प्रातिपदिकं भवति। स्त्रीलिङ्गमस्ति स्त्रीलिङ्गस्य विवक्षा अस्ति। तत्र स्त्रीलिङ्गस्य विवक्षा अस्ति इति कृत्वा टाप् प्रत्ययः टाप् प्रत्ययस्य टकार पकारयोर्लोपे तत्र आकारः अवशिष्यते। तर्हि तत्र अग्निचित्या इति भवति। अग्निचित्या इति आकारान्त स्त्रीलिङ्गशब्दः तत्र अस्ति अग्निचित्या। तस्मात् सुप्रत्ययः तस्य सुप्रत्ययस्य पुनः लोपः तदा अग्निचित्या इति रूपं भवति। एवम् अनेन सूत्रेण अग्निः इति तस्मिन् विषये तत्र चित्त्यः इति अग्निः इति अग्नेः चयनम् इत्यर्थे अग्निचित्या इति शब्दद्वयं तत्र निपातितमस्ति। तावदेव अस्मिन् विषये वक्तव्यमस्ति। अहमेवं करिष्यामि। इदानीं प्रेषादिसर्गप्राप्तकालेषु कृत्याश्च इति एकमस्ति। तद् इदानीं पर्यन्तम् आगतं नास्ति। तस्मिन् विषये किञ्चित् वदामि। एतावत् पर्यन्तं वदामि। इतः वाक्यद्वयं तत्र अस्ति। एतत् पूर्वकृदन्तप्रकरणस्य अनन्तरं वदामि। एतस्य विवरणम् अहम् अग्रे करिष्यामि। एतद् इदानीं किञ्चित् अहं पार्श्वे स्थापयामि। कारणं किञ्चित् विषयः किञ्चित् उपरितनविषयः यदा वयं किञ्चित् इतोपि अभ्यासः भवति तदा एतद् अवगन्तुं किञ्चित् इतोपि सरलं भवति। तेन कारणेन तद् मां कोऽपि किञ्चित् पूर्वकृदन्तप्रकरणस्य अन्ते मां स्मारयतु। अत्रापि एकं किञ्चित् अहं किञ्चित् पेण्डिङ्ग् स्थापयामि। अग्रिमसूत्रेपि किञ्चित् स्थापयामि। अत्र एतद्द्वयं पूर्वकृदन्तप्रकरणस्य समाप्तौ अहं पुनः विवरणं करिष्यामि। तदा भवताम् एतद् अवगमनाय किञ्चित् सरलं भवेत्। कारणम् अत्र बहवः नवीनाः ते प्रथमवारं वैयाकरणसिद्धान्तकौमुदीं पठन्तः उपविष्टाः सन्ति। तेन कारणेन अहं पार्श्वे स्थापयामि। अन्यथा एतस्य विवरणम् अद्य अहं करिष्यामि। श्वः आरभ्य तेषां पठितुं कदाचित् मनः एव न भवेत्। तेन किञ्चित् एतत् किञ्चित् पार्श्वे स्थापयामि। एतत् सृष्ट्वा पुनः कदाचित् अन्कान्शियस् भवेत्। पार्श्वे भवतु, पश्यामः। अहम् अस्मि, कालः अपि अस्ति, अहं पाठयामि, चिन्ता न करणीया। परन्तु एतद् अहं किञ्चित् वदामि। एतत् सूत्रम् आगतं वा प्रैषादिसर्ग इति विषयः न आगतः इति मन्ये। न आगतः। कृत्यप्रत्ययः भावार्थे कर्मार्थे इति वयं पूर्वं दृष्टवन्तः। तर्हि तत्र एवमस्ति सूत्रमस्ति, पश्यतु। प्रैषादिसर्ग आगच्छति, अग्रे अग्रे आयाति। एतत् सूत्रं वयं पठामः, तृतीये पादे वयं पठामः। तदापि भवताम् अत्र मध्ये चर्चाविषयः आगतः इति कृत्वा प्रैष अतिसर्ग प्राप्तकाल इति अर्थेषु अपि कृत्यप्रत्ययाः भवन्ति। भवतः कदाचित् स्मरेयुः, मम आरम्भदिवसेषु यदा अहम् एतस्मिन् विषये प्रतिपादितवान् आसम्। भवन्तः स्मरन्ति इति मन्ये। यदि न स्मरन्ति केचन नूतनाः सन्ति इति कृत्वा अहं तदा यद् विवृतवान् तत् पुनरेकवारं पुनः सम्प्रेषणं भवति। इदानीं पश्यतु। भवतां पुरतः इदानीम् एकः स्लैड् दृश्यते। एतद् अहं तस्मिन् दिने उक्तवान् आसम्। कृत्यप्रत्ययानाम् अर्थाः नाम के भवन्ति? भावः,
कर्म अनन्तरं प्रैषः अतिसर्गः प्राप्तकालः इति एतेषु अर्थेषु कृत्यप्रत्ययानां प्रयोगः भवति। तयोस्तु कृत्यक्तखलर्थाः इति सूत्रं वयं पठितवन्तः। तयोस्तु कृत्यक्तखलर्थाः इति सूत्रं वयं पठितवन्तः। तस्मात् वयं भावार्थः अनन्तरं कर्मार्थ इति विषयद्वयं तत्र आगतम्। तदनन्तरं पुनः त्रयः अर्थाः सन्ति। प्रैषार्थे अतिसर्गार्थे प्राप्तकाले च अर्थे कृत्यप्रत्ययानां प्रयोगः भवति। तस्मात् तत्र पश्यतु भावार्थः इत्यस्य उदाहरणं तद्दिने कथं भावार्थे प्रयोगः इति एतत् सर्वम् इदानीम् अहं न वदामि। एतत् सर्वम् अस्माभिः दृष्टं पूर्वम्। एतत् इदानीन्तनविषयः नास्ति। एषः कर्मार्थः भवति। कर्मार्थेपि एवमेवम् अस्ति। तत्र अस्तु पश्यतु प्रैषार्थः नाम एषः पुनस्मरणाय एतत् दर्शयामि। प्रैषार्थे कृत्याः इत्युक्ते पश्यतु प्रैषः नाम किमस्ति? प्रैषः नाम अस्माकम् अपेक्षया ये कनिष्ठाः तेषां कार्ये नियोजनम् इति प्रैषः। यदा उदाहरणं किञ्चित् एवमस्ति त्वया पेयम् आनेतव्यं, त्वया अत्र स्थातव्यं, त्वया सम्मार्जनं करणीयम् इत्यादि अस्ति। अस्माकम् अपेक्षया ये कनिष्ठाः भवन्ति तेषां कार्ये नियोजनं प्रैषः। अतिसर्गार्थे कृत्याः अतिसर्गार्थेपि कृत्यप्रत्ययाः भवन्ति। तत्र एवमस्ति इच्छाम् अनुसृत्य कार्यं कर्तुं कस्मैश्चित् अनुमतिः दीयते इति अतिसर्गः। अतिसर्गः नाम सः किम् इच्छाम् अनुसृत्य कार्यं कर्तुं कस्मैश्चित् अनुमतिः दीयते इति अतिसर्गः। यथा त्वया दुग्धं पातव्यम् इति माता पुत्रं वदति। त्वया दुग्धं पातव्यम् इति वदति। इच्छा अस्ति चेत् पिबतु इत्यर्थः, अन्यथा न, अन्यथा मास्तु। स्वास्थ्यरक्षणाय भवत्या प्रातः धावनं करणीयं। तद् मम कार्यं वा कथनमिति कुर्वन्ति वा न कुर्वन्ति इति एकैकस्य विचारः। तत्र स्वातन्त्र्यमस्ति। तृतीयः विषयः प्राप्तकालः। प्राप्तकालार्थे कृत्याः। तत्र यस्य कार्यस्य समयः सम्प्राप्तः तत् कार्यं प्राप्तकालार्थकम् इति कथ्यते। यदा पश्यतु तत्र चित्रेण सम्यक् ज्ञायते। त्वया इदानीं धावितव्यम्, अन्यथा बस् या ट्रैन् निर्गच्छति। त्वया इदानीं धावितव्यम्। एवमेव भवता शयनं त्यक्तव्यं। प्रातःकाले 5:30 शयनं त्यक्तव्यं। सार्धषड्वादने पुनः व्याकरणवर्गः भवति। तर्हि भवता 6:30 किञ्चित् म्यूट् करोतु। 6:30 उत्थवर्गः अस्ति इति त्यक्तव्यं निद्रा इति एकः विषयः। एवं प्राप्तकालः इति एवमस्ति। अनन्तरम् अतिसर्गः नाम एतदस्ति। तदनन्तरं प्रैषः नाम एतदस्ति। एवं त्रिषु अर्थेषु अपि कृत्यप्रत्ययानां प्रयोगः भवति इति अस्ति। तावदेव एतत् तत्र वक्तव्यम्। रैट्। तर्हि प्रैषादिसर्गप्राप्तकालेषु तस्य कानिचन उदाहरणानि दत्तानि सन्ति। त्वया गन्तव्यं, त्वया गमनीयं, त्वया तत्र गम्यम् इति अस्ति। तावत्पर्यन्तम् इदानीं तत्र त्यक्त्वा तत्र एकं द्वित्रि तत्र शब्दाः सन्ति। तत्र तद् अहम् इदानीं तत्र पार्श्वे स्थापयामि। तदनन्तरं पुनः इतोपि एकं सूत्रमस्ति अर्हेः कृत्यतृचश्च इति। तदपि अग्रे आयाति, तदा वयं तदा पश्यामः। एतावदुक्त्वा एतस्य सूत्रस्य विवरणम् अहं तत्र समापयामि। कस्य सूत्रस्य? चित्याग्निचित्ये इति सूत्रम् अहम् अत्र विरमामि तस्मिन् सूत्रे। किमर्थम् इत्युक्ते अन्यत् अहं पूर्वोक्तप्रकारेण वयं किञ्चित् अनन्तरं पश्यामः। अहं सूचयिष्यामि। यदा पूर्वकृतन्तप्रकरणस्य अनन्तरम् एतद् वयं पश्यामः। एतस्मिन् प्रकरणे इदानीं वयम् एतस्य प्रकरणस्य एतद् एकं महत्त्वपूर्णं प्रकरणम् इदानीं समाप्यते। अन्तिमं सूत्रम् एतस्मिन् प्रकरणे कृतन्तकृत्यप्रकरणस्य अन्तिमं सूत्रं भवतां पुरतः इदानीं दृश्यते। किमस्ति? पश्यतु। भव्य गेय प्रवचनीय उपस्थानीय जन्य आप्लाव्य आपात्या वा इति सूत्रमस्ति। भव्य गेय इति सूत्रस्य उच्चारणम्।
इति पूर्णं सूत्रस्य उच्चारणमेव भवति। तत्र के शब्दाः भवन्ति इति पश्यामः वयं। भव्यश्च, गेयश्च, प्रवचनीयश्च, उपस्थानीयश्च, जन्यश्च, आप्लाव्यश्च, आपात्यश्च तेषाम् इतरेतर योगद्वन्द्वः। इतरेतर योगद्वन्द्वः। प्रथमा बहुवचनं। प्रथमा बहुवचनमस्ति। तत्र वा इति अव्ययम्। तत्र वा इति अव्ययम्। तत्र किमस्ति? विकल्पेन निपातनं क्रियते। कस्य कस्य निपातनं क्रियते? भव्य, गेय, प्रवचनीय, उपस्थानीय, जन्य, आप्लाव्य, अनन्तरम् आपात्य एतेषां शब्दानां तत्र निपात्यते, विकल्पेन निपात्यते इति। तत्र भव्यादयः शब्दाः कर्तरि वा निपात्यन्ते, अर्थात् एते कर्तरि निपात्यन्ते इति अस्ति। निपात्यन्ते इति कर्तरि निपात्यन्ते। तत्र अनुवृत्तिः अस्ति। कर्तरि इति तत्र पश्यतु, कर्तरि इति अनुवृत्तिः भवति। वस्तुतः कृत्यप्रत्ययः भावार्थे कर्मार्थे, तर्हि अत्र निपात्यते कर्तरि, कर्तृर्थे निपात्यते। तत्र कर्तरि कृत् इति सूत्रात् कर्तरि इति अनुवर्तते। अन्य सर्वं यथा पूर्वं चलति। कारणं तत्र एवमस्ति, तत्र लिखितमस्ति इति भावकर्मणोः प्राप्तयोः कर्ता च वाच्यः इति पक्षे उच्यते। तदेव एतस्य महत्त्वम् इति। तत्र तयोरेव कृत्यक्तखलर्थाः इति भावकर्मणोः प्राप्तयोः कर्ता च वाच्यः इति तत्र पक्षे उच्यते। एतस्य निपातनं नाम तदस्ति। किं? तयोः कृत्यक्तखलर्थाः इति कृत्यप्रत्ययानां प्रयोगः भावार्थे कर्मार्थे भवति इति पूर्वमुक्तमस्ति। तर्हि पूर्वमुक्तं तदनन्तरं पुनः किं भवति? तत्र कर्तरि इति तत्र निपात्यते। पाक्षिकं निपातनं, पाक्षिकं निपातनम् अस्ति। पाक्षिकं निपातनम् अस्ति, अर्थात् पक्षे विकल्पेन तद्विधीयते। अन्य कृत्य भावार्थे अनन्तरं कर्मार्थे तु अर्थः अस्ति एव। कर्तृर्थे अत्र विशेषतया अत्र निपात्यते इत्यर्थः। एकैकं शब्दं पश्यामः। तत्र किमस्ति? प्रथममस्ति भव्य इति शब्दः। भवति इति भव्यः, भवति इति भव्य, भव्यः इति शब्दः भूधातु अथवा इति एकं पाक्षिकं रूपं कर्तृर्थे। भव्यम् अनेन वा इति, अर्थात् भूधातोः भवति इति भव्यः इति कर्तृर्थे, भव्यम् अनेन इति कर्मार्थे वा भावार्थे। तथा प्रसिद्ध धातु अस्ति भूधातु। भूधातोः भूसत्तायाम् इति अस्ति। भूधातु कति प्रकारकमस्ति? भूसत्तायां, भू अवकल्पने, भूप्राप्तौ इत्यादि भूधातुरेव तत्र त्रिधातुः अस्ति। भूषा भिन्नम् अस्ति। तत्र भूधातु एतस्य विषये किमपि वक्तव्यं नास्ति। तर्हि साक्षात् प्रक्रियां प्रति गच्छामः। भू इति धातु, भूधातोः किं भवति? भूधातोः तत्र यत् प्रत्ययः भवति। भूधातोः यत् प्रत्ययः अत्र निपात्यते। निपातनमेव अस्ति खलु, निपातनमेव अस्ति। सूत्रस्य एतत् किमपि नास्ति। भू इति भवति, तस्य किं भवति? ऊकारस्य गुणः ओकारः, तस्य पुनः अवादेशः एवं भवति। भू सार्वधातुकार्धधातुकयोः इति गुणः भो अनन्तरं य, तदनन्तरम् आद्वयी प्रत्यये इति सूत्रेण तत्र किं भवति? अवादेशः, अवादेशः। तर्हि भ अनन्तरम् अव अव अनन्तरं य अभवत्, रूपम् अभवत्, भवति भव्य इति भवति। भव्य इति प्रातिपदिकं। तस्मात् सुप्रत्यये
तत्र ऋत्विसर्गे भव्यः इति कर्तृर्थे रूपमस्ति। भव्यः इति कर्तृर्थे रूपं भवति, भव्यः इति। इति एते कृत्यान्ताः कर्तरि वा निपात्यन्ते इत्युक्तं पक्षे तयोरेव सकर्मकात् कर्मणि अकर्मकात् तु भावे ज्ञेयः इति कौमुदी। एकं वाक्यं कौमुद्याः दृष्ट्वा अग्रे गच्छामः। एते एते कृत्यान्ताः कर्तरि वा निपात्यन्ते पक्षे तयोः सकर्मकात्, सकर्मकधातुः अस्ति चेत् कर्मणि अनन्तरम् अकर्मकधातोः भावे इति अर्थः ज्ञातव्यः। भवन्तः जानन्ति यदा सकर्मकधातुः अस्ति चेदेव कर्मणि प्रयोगः भवति खलु, अकर्मकधातुः अस्ति चेत् भावे प्रयोगः भवति। अकर्मकधातोः कर्तृर्थे भावार्थे प्रत्ययाः भवन्ति, सकर्मकधातोः कर्तरि कर्मणि भावे च, कर्तरि कर्मणि च भवति। एवं लक्कर्मणि च लक्कर्तरि च भावे च अकर्मकेभ्यः इति एकं सूत्रमस्ति। लक्कर्मणि भावे च, लक्कर्मणि भावे च अकर्मकेभ्यः इति सूत्रं तत्र दृष्टं यद् अतिगन्धप्रकरणे अस्ति। अस्तु, तदनन्तरं पुनः अग्रिमं रूपं किमस्ति? अग्रिमं रूपमस्ति किं रूपं? गेयः इति अस्ति खलु। गेयः, गायति इति गेयः, गायति इति गेयः, गायति इति गेयः। तत्र कः धातुः भवति? गै। गै शब्दे, गै शब्दे इति धातुः अस्ति। गै इति धातु, गै शब्दे इति धातोः भ्वाति प्रकरणे गायति इति रूपनिष्पत्तिः भवति। गायति इति भवति गै धातु। गै धातु परस्मैपदी अकर्मक धातु अनिट्, गायति इति रूपं भवति। गायति इति गेयं, साम्नामयं, साम्नामयम् इति अस्ति। अर्थात् सामवेदस्य मन्त्राणां गायनं भवति, तदर्थं तत्र गायति इति गेयः इति उच्यते। साम्नामयम् इत्युक्तं गेयं सामानेन वा इत्यादि, तद् भिन्नं। तत्र कर्मणि प्रयोगे वा भावे प्रयोगे तत्र गेयम् इति भवति। तत्र कथं रूपं भवति? गै, गै धातु, तत्र एवं नियमः अस्ति। एतस्य विषये किञ्चित् वदामि। किमस्ति? गै, गै धातु, तस्मात् तत्र गै धातोः एक वैशिष्ट्यमस्ति। तद् यदा ऐकारान्त तत्र एवमस्ति, एकं सूत्रमस्ति, आदे च उपदेशे अशिति इति एकं सूत्रमस्ति। तदेकवारं पश्यामः। आदे च उपदेशे अशिति इति भवतां पुरतः इदानीम् एकं सूत्रं दृश्यते। आत् एचः उपदेशे अशिति इति अस्ति तत्र पदच्छेदः। आत् एच उपदेशे अशिति इति। एतस्य वैशिष्ट्यं नाम ये धातवः एजन्ताः भवन्ति। एजन्ताः इत्युक्ते ए ओ ऐ औ इति एजन्ताः। एजन्तानां धातूनां किं नाम? तत्र उपदेशे, उपदेशे एजन्ताः, अर्थात् धातुपाठे उपदेशे एजन्ताः। यदा अत्र वयं पश्यामः, यदा अस्माकं धातु पश्यतु, उपदेशः कथमस्ति? गै इति उपदेशः। गै उपदेशः नाम यदा प्रथम उच्चारणम्, उपदेशः अद्योच्चारणं, तत्र गै इति अस्ति। पश्यतु, तत्र अन्तिमस्वरः कः? ऐ। तर्हि अयं धातुः एजन्तः धातुः अस्ति। एजन्तः धातुः, एजन्तः नाम ए ओ ऐ औ अन्ते भवति चेत् एजन्तः इति उच्यते। तर्हि अत्र गै इति एजन्तधातुः अस्ति। किमर्थं? तत्र ऐकारः अन्ते अस्ति। तर्हि किं भवति? यदि एजन्त उपदेशे एजन्तः धातुः, तस्य किं भवति? आकारादेशः भवति। आकारादेशः भवति। यदा उदाहरणाय तत्र पश्यतु, ग्लै धातु ग्ला इति भवति, गै धातु गा इति भवति, एवं भवति। तर्हि एतस्य आधारेण तत्र गै इति धातु भवति। गै धातु भवति चेत् प्रथमं किं भवति? तस्य आदे च उपदेशे अशिति इति सूत्रेण अत्र किं भवति? गै इत्यस्य स्थाने गा इति भवति।
गा इति भवति। तर्हि गा धातुः भवति इदानीं। तदनन्तरं या, गा धातोः या इति भवति। गा धातोः या इति भवति चेत् तत्र पुनः किं भवति? तत्र ईद्यति इति वयं दृष्टवन्तः। ईद्यति यदा यत्प्रत्यये परे किं भवति? आकारान्तस्य धातोः ईकारः भवति। ईद्यति इति सूत्रं वयं पठितवन्तः। तर्हि किं भवति? ई या इति भवति। गीया ईद्यति इति सूत्रं स्मरतु। एतद् इदानीम् आगतं सूत्रम् अस्माभिः अस्मिन् प्रकरणे अस्माभिः पठितं सूत्रमस्ति एतत्। गीयति इति भवति। गीया इति भवति। गीया इति भवति चेत् तदनन्तरं पुनः गुणः भवति। गुणः भवति, सार्वधातुकगुणः भवति। तर्हि किं भवति? गेय इति भवति। गे गुणे गेय इति गेय इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये रुत्वे विसर्गे गेयः इति रूपं भवति। गेयः इति रूपं भवति। एवम् अन्ये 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 शब्दाः अपि द्रष्टव्याः। तत्र अपरशब्दः कः अस्ति? प्रवचनीयः इति शब्दः अस्ति। प्रवचनीयः इति शब्दः प्रवचनीयः इति शब्दः कः भवति? तत्र प्र उपसर्गः, तदनन्तरं वच धातु, वच धातु भवति। वच परिभाषणे इति धातु अस्ति। अदादि प्रकरणे वच धातु वक्ति, वक्तः वचन्ति इति। तद् वयम् इतः पूर्वमपि एषः धातु आगतः। वचन्ति इति न वक्तव्यम् इति तदा अहम् उक्तवान्। वक्ति वक्तः इति प्रयोगः अस्ति। वचन्ति इति प्रयोगः सामान्यतः नास्ति, केवलं तत्र रूपसिद्धिं दर्शितमस्ति। एतस्मिन् विषये वयं पूर्वं चर्चां कृतवन्तः। तर्हि प्रा उपसर्गपूर्वक किं भवति? यदा प्रवचनीयो गुरुः अथवा प्रवचनीयो गुरुणा वेदः इति अर्थे प्रवचनीयो गुरुः इति तत्र किं भवति? किमस्ति रूपं? किमस्ति? प्रवचनीयः इति रूपमस्ति न? प्रवचनीयः अनीय प्रत्ययः तत्र प्रवचनी प्रवच अनीय, प्रवच अनीय इति भवति चेत् प्रवचनीय इति भवति। तदनन्तरम् एतत् सर्वं पुनः वक्तव्यं नास्ति, एतद् भवन्तः जानन्ति। प्रवचनीयं पुनः उप उपसर्गपूर्वकस्था धातु, तस्मात् उपस्थानीय इति रूपं भवति। तदनन्तरं पुनः अग्रिमं किमस्ति? अग्रिमः शब्दः अस्ति जायते असौ इति जनधातोः जन्यः। जायते असौ इति जनधातोः इति। उपतिष्ठते इत्यर्थे उपस्थानीयः इति शब्दः। उपतिष्ठते इत्यर्थे। आप्लवते असौ, आप्लवते असौ इति तदहं वदामि एकनिमेषः। तत्र वच धातु वयं दृष्टवन्तः। इदानीं स्था धातुं वयम् इतः पूर्वं दृष्टवन्तः। यत् नवीनधातवः सन्ति चेत् वदामि, अन्यथा पुनः तस्य आवश्यकता नास्ति। जन वयं दृष्टवन्तः। जन धातु इतः पूर्वमपि कुत्रचित् आगतम् इति मन्ये। जन जन प्रादुर्भावे, जन प्रादुर्भावे इति धातु जायते इति। तस्मात् किं भवति? जायते असौ इति जन्यः। जायते असौ इत्यर्थे जन्यः। जन धातोः या निपातितः शब्दः। तेन कारणेन सूत्राणाम् अन्वेषणं, सूत्राणां विषये चिन्तनस्य आवश्यकता एव नास्ति। जन धातोः जन्य अभवत्। प्र उपसर्गपूर्वक वच धातोः प्रवचनीय। उप उपसर्गः उप उपसर्गपूर्वक स्था धातोः उपस्थानीय। एवं शब्दानां पुनः किमस्ति? आप्लवते असौ इत्यर्थे का? आप्लाव्यः इति रूपमस्ति। आप्लाव्यः तत् एकवारं पश्यामः। प्लु इति धातु, प्लु इति धातु अस्ति। तत्र किमस्ति? प्लु इति आप्लाव्यते इति अर्थे। आप्लवते प्लु धातु भुवाति। प्लवते प्लवेते प्लवन्ते इति आत्मनेपदमस्ति। तर्हि आ उपसर्गपूर्वक प्लु धातोः किं रूपं निष्पद्यते? तत्र आप्लाव्य इति रूपं निष्पद्यते। प्लु उपसर्गपूर्वक आ उपसर्गपूर्वक प्लु धातोः आप्लाव्य
इति शब्दः भवति आप्लाव्य। तदनन्तरं किमस्ति अप्लाव्यः इति अस्ति तत्र आ अनन्तरं प्लू धातु तस्मात् या तदनन्तरम् उकारस्य वृद्धि औकारः भवति निपातनेन दर्शयामि एकवारम् आ उपसर्गपूर्वक प्लुव धातु एतत् किञ्चित् विशिष्टमस्ति तेन किञ्चित् एवम् अस्ति तर्हि दर्शयामि आ प्लुव या इति भवति तत्र प्लुव नै प्लु या इति भवति प्लु या इति भवति तत्र पुनः गुणः भवति तर्हि आ अनन्तरं प्लो आप्लव इति अस्ति खलु आप्लो या इति भवति आप्लो या पुनः अवादेशः भवति आ प्लव प्लव इति भवति प्लव या पश्यतु आप्लव्य इति रूपं भवति आप्लव्य क्षम्यताम् उकारस्य पुनः वृद्धिरपि अस्ति उकारस्य गुणः नास्ति उकारस्य वृद्धिः निपात्यते तदा एव एतद् रूपं भवति उकारस्य वृद्धिः निपात्यते आ प्लौ रैट् इदानीं भवति एवं रूपं भवति आप्लाव आप्लाव अनन्तरं या आप्लाव या आप्लाव्य इति भवति आप्लाव्य एवं भवति आप्लाव्य इति भवति आप्लाव्य इति प्रातिपदिकं तस्मात् सुप्रत्ययरुक्ते विसर्गे आप्लाव्यः इति रूपं भवति आप्लाव्यः इति तदनन्तरं पुनः एकम् इतोपि रूपमस्ति तत्र आङ्पूर्वक पत् धातु आङ्पूर्वक पत् धातु आङ्पूर्वक पत् धातोः आपात्यः इति रूपं भवति आङ्पूर्वक तत्र इति अस्ति आपतति असौ इति विग्रहवाक्यम् आपतति असौ इति विग्रहं तत्र आपतति असौ इत्यर्थे तत्र आङ्पूर्वक पत् धातु पत् धातु वयम् इतः पूर्वं दृष्टवन्तः आ अनन्तरं पा आपत् तदनन्तरं किं रूपमस्ति आपात्यः इति भवति तत्र कर्तृर्थे ण्यत्तु प्रत्ययः तदनन्तरं तत्र उपधा वृद्धिः निपात्यते उपधा वृद्धिः निपात्यते इत्युक्ते आ पा इति वृद्धि एवं भवति उपधा वृद्धि भवति आपात् य इति निपात्यते आपात्य इति भवति आपात्य इति भवति आपात्य इति तदनन्तरं सुप्रत्ययः इति आपात्यः इति रूपं भवति पश्यतु तर्हि एतत् सूत्रम् एवं भवति भव्य गेय प्रवचनीय उपस्थानीय जन्य आप्लाव्य आपात्या वा इति तत्र उक्तम् एते कृत्यान्ताः कर्तरि वा निपात्यन्ते पक्षे तयोरेवेति सकर्मकात् कर्मणि अकर्मकात् तु भावे ज्ञेयाः इति अस्ति एतत् सर्वं वयम् इदानीं दृष्टवन्तः भवति इति भव्यः भव्यमनेन वा गायति इति गेयः साम्नामयं गेयं सामानेन वा इत्यादि तत्र एतत् सूत्रमस्ति 2823 अस्ति तत् पुरातनं पूर्वं सूत्रमस्ति शक्ति लिङ् इति च तत्र तिष्ठतु अहं पूर्वम् उक्तवान् एतद् वाक्यद्वयम् अहम् एतद् अन्ते विवरणं करिष्यामि इति पूर्वम् उक्तवान् आसम् तेन कारणेन एतद् अहम् अत्र स्थापयामि एतद् पूर्वकृतन्तप्रकरणस्य अन्तपर्यन्तं पुनः एतद् वाक्यद्वयं पूर्वसूत्रस्यापि वाक्यद्वयमस्ति एतस्य सूत्रस्यापि वाक्यद्वयमस्ति तद् वाक्यद्वयस्य विवरणम् अहम् अनन्तरम् अग्रे करिष्यामि इति कृतन्तकृत्यप्रकरणम् अत्र समाप्तम् इति एकः दीर्घः विषयः
महत्त्वपूर्णः विषयः कृदन्तकृत्यप्रकरणमिति आहत्य अस्मिन् एतत् मध्ये प्रकरणत्रयं भवति। कृदन्तकृत्यप्रकरणं, पूर्वकृदन्तप्रकरणम्, उत्तरकृदन्तप्रकरणम् इति प्रकरणत्रयं। तेषु कृदन्तकृत्यप्रकरणमिति प्रथमः भागः, प्रथमप्रकरणम् अत्र समाप्तम्। शान्तिमन्त्रेण वर्गस्य समाप्तिं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।